वापीतटे वामभागे वामदेवस्य देवी स्थिता वन्द्यमाना मान्या वरेण्या वदन्या पाहि गर्भस्थजन्तून् तथा भक्तलोकान् श्रीगर्भरक्षापुरेया दिव्यसौन्दर्ययुक्ता सुमङ्गल्यगात्री धात्री जनित्री जनानाम् दिव्यरूपां दयार्द्रां मनोज्ञां भजे त्वाम् आषाढमासे सुपुण्ये शुक्रवारे सुगन्धेन गन्धेन लिप्तां दिव्याम्बराकल्पवेशाम् वाजपेयादियज्ञेषु भक्त्या सुदृष्टां कल्याणधात्रीं नमस्ये वेदिकां च स्त्रियो गर्भरक्षाकरीं त्वां बालैः सदा सेविताङ्घ्रिं गर्भरक्षार्थमारादुपैतु प्रपीठं ब्रह्मोत्सवे विप्रवेद्यां वाद्यघोषेण तुष्टां रथे सन्निविष्टां सर्वार्थदात्रीं भजेऽहम् देववृन्दैरपीड्यां जगन्मातरं त्वाम् एतत्कृतं स्तोत्ररत्नम् गर्भरक्षार्थमातृप्तबालाम्बिकायाः नित्यं पठेद्यस्तु भक्त्या पुत्रपौत्रादिभाग्यं भवेत्तस्य नित्यं श्रीदेवी मातर्नमस्ते।